ଚତୁର୍ଥ ପାଳି ପୂଜା ଆମର। ନମସ୍କାର କରୋ ବିଶ୍ୱ ବ୍ରହ୍ମଣାନୀତ ମୁଦ୍ରା ପବିତ୍ର ଭୂପେଣ ଧାରୟେତ୍ ସର୍ବକର୍ମସୁ। ଓಂ ବିଷ୍ଣୁ ସର୍ବମଙ୍ଗଳ ମଙ୍ଗଲ୍ୟେ ପରମଙ୍ଗଳକର ଶିବଂ ନାରାୟଣଂ ନମସ୍କୃତ୍ୟଂ ସର୍ବକର୍ମାଣि କାରୟେ। ନମସ୍କାର କରୋ ଅଭିନୀତାର୍ଥ ସିଦ୍ଧ୍ୟର୍ଥଂ ପୂଜିତ ସଦାଶିବ ସର୍ବବିଘ୍ନ ବିନାଶାୟ ଗଣାଧୀପତये ନମଃ। ओम भूरसि भूमिरसि दितिरसि विश्वधाया विश्वस्य भुवनस्य धरित्री पृथिवीं गच्छाः पृथिवीं दुर्गः पृथिवीं वायुंसि धान्यमसि धूरि देवा धूरि यज्ञपति धूरिमाजिर्गतं गादिककलशं वैसत्वाः विसन्तं तव पुनर्यामि निवर्तस्वसारं दुःखेरुधार वैस्पति पुनर्वा विशताग्र्यो नमो पन्नाय च पन्नसदाय च नमः विग्रमाणाय च विघ्नते च नमो राक्षितति च नमः प्रतिशति च नमस्कृभ्यो नमस्कृभ्यश्चवो नमः। नमो वर्षग्रीकेभ्यो देवानाभ्यो भूतेभ्यो नमो विचिनर्तेभ्यो आदित्येभ्यो या फलिनी या फला पुष्पाया च पुष्पिणी बृहस्पति पुष्पास्थानो उच्चत्वं रसस्वभावाभ्यावा चन्द्रा बृहस्पति यशो भोगास्तोमातिन्द्र सोमापतिबद्रता गन्धद्वारान् व्याधस्तान् सर्वविकारान् ହନୁମାନ ମେଳା ଚତୁର୍ଥ ପାଳି ଏଇଟା। ପାଞ୍ଚ ପାଳିର ହୋମ ହବ। ସପ୍ତଦୀପାତ ଉଦରେ ସର୍ବତୀର୍ଥା।